अत्र पादे तावत् चोदनालक्षणोक्तो धर्मः इति अत्र चोदनायाः धर्मे प्रामाण्यं निरूपितं। सर्वं वाक्यं सावधारणम् इति न्यायेन चोदनैव प्रमाणं, चोदना प्रमाणमेव इति द्वयम् अत्र आगतं वर्तते। अत्र प्रत्यक्षसूत्रे चोदनैव प्रमाणम् इत्यर्थम् अत्र विचारः गतः। उपरितः वर्तिष्यते अत्र पादान्तरे तत्र चोदना भिन्नानां वेदभागानां कथं प्रामाण्यसम्पादनम् इति अत्र वर्तते। चोदना प्रमाणमेव इति विषयः अत्र पूर्वम् अत्र आरब्धः। कथम् इत्युक्ते शब्दस्य अर्थप्रत्यायकत्वविषये प्रथमतः औत्पत्तिकसूत्रे तावत् शब्दार्थसम्बन्धयोः नित्यत्वं साधितम्। अत्र तत्रैव आकृतिग्रन्थे अर्थस्य नित्यत्वमपि अत्र उक्तं। पूर्वस्मिन् षष्ठाधिकरणे शब्दनित्यत्वं साधितम्। आकृत्यधिकरणे पुनः अर्थनित्यत्वं। तर्हि अवशिष्टं किम् अस्ति इत्युक्ते शब्दो नित्यः, अर्थो नित्यः, शब्दार्थसम्बन्धोऽपि नित्यः। तथापि वाक्यस्य कृत्रिमत्वात् पौरुषेयत्वम् इति मत्वा तत्र अलौकिके धर्मे वाक्यस्य प्रामाण्यं न भवति इति आक्षेपः। यतोहि चोदना नाम विधिवाक्यं, वाक्यस्य अर्थप्रत्यायकत्वं नास्ति इति पूर्वपक्षः। अत्र विशेषो वर्तते। पूर्वपक्षस्तु वाक्यस्य अर्थप्रत्यायकत्वं नास्ति, अतएव क्वचित् ग्रन्थे वाक्यार्थप्रत्यायकत्वाधिकरणम् इति लिखन्ति। सिद्धान्तसूत्रे एकदेशं स्वीकृत्य तद्भूताधिकरणम् इति लिखन्ति, वाक्याधिकरणम् इत्यपि अत्र लिखन्ति। अत्र शास्त्रदीपिकानुसारेण वदामि। शास्त्रदीपिकायां तु अत्र न्यायाभासतमच्छन्दशास्त्रतत्त्वार्थदर्शिकां कुमारिलं मतेनाहं करिष्ये शास्त्रदीपिकाम् इति प्रतिज्ञा कृता। को विशेषः इत्युक्ते यथा स्वमतं स्थापयितुम् इच्छन्ति अथवा अत्र शास्त्रतत्त्वार्थदर्शिकाम् इत्यस्ति खलु, तत्र किं स्वारस्यम् इत्युक्ते शास्त्रमिति सूत्रं, भाष्यम् एवं वार्तिकं। कुमारिलमतेनाहम् इति उपरि वक्ष्यमाणं सूत्रं, भाष्यम् इति द्वयं स्वीकुर्मः। किमर्थं मया अयं प्रयासः क्रियते इति वदामि। तर्हि ग्रन्थपर्यालोचने सूत्रार्थः यद्यपि स्पष्टतया नोक्तः, परन्तु सूत्रार्थे ये सन्देहाः भविष्यन्ति तस्य निराकरणं सम्यक् कुर्वन्ति। एवं क्वचित् बहुषु स्थलेषु भाष्यार्थ आविष्करणम् अत्र स्पष्टं भवति। शास्त्रदीपिकापठनानन्तरं भाष्यं पश्यामः चेत् तर्हि अन्वये एव तदानीं सुलभतया भवति इति। क्वचित् अत्र भाष्यवाक्यं तथैव उपादीयन्ते, अत्रापि अस्ति, अहं सूचयिष्यामि। इत्युक्ते भाष्यार्थाविष्करणं सम्यक् अत्र कृतं वर्तते। किमर्थं मया इदमुच्यते इत्युक्ते यथा भाष्यार्थवर्णनं क्रियते, कुमारिलमतेनाहम् इति भाटमतानुसारेण क्रियते, ते प्राभाकरमतखण्डने बद्धादराः। तदानीम् अस्माकं ग्रन्थपर्यालोचने कदाचित् एवं भवति, पूर्वपक्षी तावत् प्राभाकरः इति भ्रान्तिः स्यात्, ग्रन्थशैली एवं वर्तते, परन्तु तथा न। अत्र शास्त्रे नाम भाष्ये पूर्वपक्षित्वेन यो अभिमतः स एव अत्रापि पूर्वपक्षी, तस्यैव अत्र निराकरणं क्रियते। परन्तु क्वचित् स्थलेषु साक्षात् पूर्वपक्षखण्डनम् अकृत्वा अत्र एकदेशीमतं प्रथमतः व्युत्पाद्य तत्खण्डनपुरस्सरम् अत्र स्वसिद्धान्तं स्थापयिष्यन्ति एते आचार्याः। प्रकृत अधिकरणे तथा एव भवति। यद्यपि शब्दार्थसम्बन्धः औत्पत्तिकः, तथापि औत्पत्तिकः इत्युक्ते को लाभः? वृद्धव्यवहारात् अत्र सम्बन्धग्रहणं भवति इत्यायाति। वाक्ये तावत् तथा वाक्यार्थस्य सम्बन्धग्रहणं न भवितुमर्हति इति प्रथमतः अत्र पक्षं स्थापयति पूर्वपक्षः। वाक्यात् वाक्यार्थप्रतीतिर्न भवति इति प्रथमतः स्थापयति। कुतः इत्युक्ते तत्र किम् अस्ति इति द्रष्टव्यम्।
वाक्यमिति साक्षात् वाक्यस्वरूपमस्ति, पदसङ्घातरूपं वाक्यमस्ति। तत्र पदानि सन्ति, पदार्थाः सन्ति, एतेषु वाक्यार्थप्रतीतिर्भवति वा इति विचार्य न भवति इति पूर्वपक्षे स्थापयितुम् इच्छति। तदेव प्रथमतः द्रष्टव्यम्। एवं न भवति इति चेत् तर्हि किं भवति? वाक्यार्थरूपं रूपं भवति, रूपा भवति चोदना, तस्य अर्थप्रत्यायकत्वं, धर्मविषये अर्थप्रत्यायकत्वं, धर्मे प्रामाण्यं नास्ति इत्येव पूर्वपक्षः। अस्ति इति स्थापनीयं सिद्धान्तिनः इति अत्र स्थितिः। अत्र सम्बन्धग्रहाभावात् प्रथमतः पदस्य करणत्वम् अस्ति वा न वा, वाक्यार्थविषये पदस्य करणत्वम् अस्ति वा इति प्रथमतः एका कोटिः स्वीक्रियते। पदस्य तु पदार्थजनने अथवा पदार्थबोधजनने अत्र क्लुप्तं सामर्थ्यं वर्तते। तेनैव वाक्यार्थबोधमपि पदेनैव भवतु इति भवति, इति भवेत्, आशङ्का भवेत् इति एका कोटिः। पदात् पदार्थो जातः खलु, तेन पदार्थात् वाक्यार्थबोधः वक्तुं शक्यते इति अपरा कोटिः इति द्वितीया। अनन्तरं तृतीयकल्पः कः इत्युक्ते, एव वाक्यार्थः इति उच्यते, वाक्यमेव किमर्थं साक्षात् कारणत्वेन न स्वीक्रियते, वाक्यमेव कारणं भवतु इति त्रेधा अत्र विकल्प्य एकैकस्मिन् पक्षे को दोषः इति वदति। अत्र पदस्य पदार्थेन साकं यथा सम्बन्धग्रहो भवति तद्वत् वाक्यार्थेन सम्बन्धग्रहः न भवति। अनन्तत्वात् वाक्यार्थानाम् एकं पदम् अनेकेषु वाक्येषु भिन्नभिन्नविषयेषु तिष्ठति, तर्हि सम्बन्धग्रहः नैव सम्भवति इति कृत्वा पदवाक्यार्थयोः सम्बन्धग्रहः अभावात् अत्र पदात् वाक्यार्थप्रतीतिः इति न वक्तुं शक्यते इति एकम्। तुल्यन्यायेन पदार्थादपि अत्र पदतुल्यकक्षे एव पदार्थस्यापि पदार्थापि बहुषु वाक्येषु अथवा वाक्यार्थविषयेषु तिष्ठन्ति इति कृत्वा कस्य केन साकं सम्बन्धग्रहः सम्भवति इति अनन्तत्वात् तत्रापि न भवति इति। तर्हि वाक्यमस्ति खलु, वाक्यात् वाक्यार्थप्रतीतिरित्युक्ते तत्र कश्चन सङ्केतः अपेक्षते। अस्मात् वाक्यात् अयमर्थो बोद्धव्यः इत्यादि कश्चन सङ्केतः अपेक्षते, अथवा सम्बन्धग्रहणमेव। पुनः धर्मे तावत् तादृश अलौकिकविषये धर्मे तादृशसङ्केतयिता नास्ति इति कृत्वा सुतरां तत्र नैव सम्भवति। सम्बन्धग्रहाभावात् पदात् वा पदार्थात् वा वाक्यात् वा वाक्यार्थप्रतीतिर्न भवति इति पूर्वपक्षः। अत्र उच्यते मध्ये केनापि एवं तत्र समाधानं दत्तमिति न। अत्र पूर्वपक्षे स्वमतदाध्याय उपरि कोटेः कल्पयित्वा तत्र त्वया एवं न वक्तुं शक्यते इति अत्र उत्पादनार्थं ते उच्यते। विनापि सम्बन्धग्रहणं पदात् वा वाक्यात्, यत्र पदम् इति पक्षमेव मया स्वीकृत्य क्रियते, अन्यत्रापि तुल्यमेव। विनापि सम्बन्धग्रहः पदात् वाक्यार्थप्रतीतिः अस्ति इति अन्यथा चेत् तदा नैव भवितुम् अर्हति। तर्हि अव्युत्पन्नानामपि बालानाम् अत्र अर्थप्रतीतिः स्यात् इति दोषः इति एकं। व्युत्पत्तिवैयत्याच्च इति द्वितीयो दोषः अत्र उक्तः। तत्तु पक्षत्रयेपि तुल्यं, तदा नास्ति। अत्र सम्बन्धग्रहाभावेपि अत्र व्युत्पत्तिवैयत्यं तु महान् दोषः। तस्मात् पदार्थज्ञानं तावत् अत्र अङ्गत्वेन स्वीकुर्मः, तर्हि उत्पत्तिवैयत्यम् अत्र निराकृतं भवति खलु इति चेत् किमर्थं? पदात् पदार्थः, वाक्यात् वाक्यार्थः। यदि पदं पदान्तरात् वाक्यात् भिन्नं पदं पदार्थं जनयति, पदार्थव्यतिरिक्तं वाक्यार्थमपि जनयति चेत् तर्हि पदपदार्थसम्बन्धग्रहणे प्रयासः किमर्थं भवति? तस्मात् उत्पत्तिवैयत्त्यम् इति यदुक्तं तथैव भवति, तिष्ठति इति कृत्वा तत्र सम्बन्धग्रहः अभावात् पदात् वा पदार्थात् वा वाक्यात् वा वाक्यार्थप्रतीतिः न भवति। अपौरुषेये अथवा अलौकिके धर्मे प्रमाणान्तरं नास्ति इति त्वया उक्तं, तस्मात् धर्मे प्रामाण्यमेव न सम्भवति इति पूर्वपक्षो जातः।
अत्र सिद्धान्तस्तु एवम् आरभ्यते सिद्धान्तकथनात् प्राक् अत्र एकदेशीमतं प्रथमतः केचन अत्र एकदेशी इति लिखन्ति वैयाकरणा इत्यपि लिखन्ति वाक्येनैव वाक्यार्थः साक्षादेव प्रतीयते इति अत्र वाक्याद् वाक्यार्थप्रतीतिः इति पक्षः प्रथमतः स्वीक्रियते उपलक्षणतश्चास्य सम्बद्धग्रहसम्भवः यथा गोपदयुक्तं वाक्यं सास्नादिवत् अन्वितवाक्यार्थं प्रतीयते इति उपलक्षणतः तत्र सम्बद्धग्रहः सम्भवति इति कृत्वा वाक्याद् वाक्यार्थप्रतीतिर्जायेत इति चेत् सत्यम् अत्र सम्बद्धग्रहः तदा भवितुमर्हति परन्तु न तु वाक्यात् अत्र न तु वाक्यात् इति उच्यते अत्र किमर्थमित्युक्ते दीर्घं वाक्यमस्ति वाक्यं शृणोति क्रमशः वाक्यश्रवणकाले पदार्थाः अत्र वाक्ये पदश्रवणकाले पदार्थाः जायन्ते पदार्थज्ञानं भवति अन्ततो गत्वा मिलित्वा एकं वाक्यार्थज्ञानं भवति मध्ये अत्र पुनः मया किमुक्तम् इति चेत् अनुवादकाले तेनैव आनुपूर्व्या तान्येव पदानि अत्र प्रतिवक्ति इति नियमो नास्ति लोके विस्मृतेपि दर्शनात् मध्ये कानिचन पदानि विस्मृतानि तदापि पदार्थज्ञानसद्भावात् वाक्यार्थज्ञानं सम्यक् भवति अत एव अत्र पाठे अनुवादकालेपि आचार्ये यत्किमपि उच्यते चेत् शिष्यः गृह्णाति पुनः अनुवादकाले अत्र वाक्यान्तरेण अथवा पदान्तरं स्वीकृत्य वाक्यान्तरेण वदति अर्थस्तु समान एव इति कृत्वा पदात् वाक्यार्थप्रतीतिः इति उच्यमाने अत्र दोषो भवति इति उच्यते तस्मात् सपक्षात् तत्रैव निराकृतः अत्र अस्मिन्नेव पक्षे उत्तरमपि द्रष्टव्यम् अन्तिमं पदम् तदेव संस्कार प्रथमादि पद संस्कृतं पूर्ववर्ण पदविषये वाक्यविषये कथम् उच्यते पूर्वपूर्णपदसहितम् अन्तिमं पदं वाक्यार्थं इति अस्ति प्रायशः वैयाकरणानामेव एवं तेषां मते कथम् उच्यते पदविषये पूर्ववर्णसहितम् अन्तिम पूर्ववर्णसहितः अन्तिमः वर्णः बोधयति इति यथा उच्यते तदेव वाक्यविषयेपि वक्तुं शक्यते इति उत्तरं दत्तम् इति चेत् अत्रापि पुनः तदापि तत्र सम्बद्धग्रहः न सम्भवति इति उक्तं सम्बद्धग्रहस्तु पदार्थात् भवति यत्र एवं सम्बद्धग्रहो न भवति इति तत्र समाधानम् अत्र पूर्वपक्षी एवमेव उक्तवान् तदुपरि अत्र मया किम् अधुना वक्तुमिच्छामि इत्युक्ते एको दोषः अत्र उक्तः खलु स एव दोषः प्राभाकरमतेपि अस्ति इति अतिदेशे क्रियते तदनन्तरम् अत्र वाक्यभेदः इति द्वितीयो दोषः समासस्थले न घटते इति तृतीयो दोषः अनन्तरं रूढिर्योगात् बलीयसी इति न्यायविरोधः इति चतुर्थो दोषः अत्र उक्तः समाधानवेलायां स्वपक्षे रूढिर्योगात् बलीयसी इति अस्य नियमः परिपाल्यते इति चतुर्थस्य परिहारम् उक्त्वा अनन्तरं तृतीयस्य परिहारम् उक्त्वा अन्ततो गत्वा वाक्यभेदः कथं न भवति इति कथनावसरे अत्र प्रक्रिया का इति उच्यते प्रथमदोषः अत्र नैव प्रसरति पदात् किमुक्तं विस्मृतपदादपि अत्र वाक्यार्थप्रतीतिर्भवति परन्तु त्वन्मते न भवति इति अत्र प्रश्ने एव न भवति पदस्य अत्र अपेक्षा एव नास्ति पदार्थजनन अनन्तरम् इति धिया स च पक्षः अत्र न समाधीयते न प्रसरति इति कृत्वा अतः ग्रन्थशैली एवं वर्तते समयो नास्ति इति मया स्थापनीयं चेत् मया सर्वम् उक्तमिति स्वीकर्तव्यम् इति कृत्वा अस्तु अत्र आचार्याः एवं लिखन्ति ये तु योग्य अर्थान्तरान्वितं पदं स्वार्थम् अभिधीयते इति मन्यन्ते तेषां पक्षेपि समानोऽयं दोषः प्रभाकरमते अधुना परामर्शते तत्रापि दोषः कुतः इत्युक्ते अत्र अर्थान्तरसमन्वितं स्वार्थं बोधनीयं चेत् तर्हि अर्थान्तरसमर्पकं पदं तत्र अपेक्षते पदज्ञानं नष्टं चेत् तत्र पदार्थ उपस्थितिर्न भवति इति कृत्वा तादृश अन्वये एव न भवति इति तेषां मतेपि तुल्योऽयं दोषः इति अत्र उच्यते अत्र को विशेषः इत्युक्ते
यदा न्यायरत्नमालायां बहवो पक्षाः अत्र ततः प्राक् प्राभाकरमतस्य अनुवादः सम्यक् कृतं वर्तते। अत्र अनुवादः एव न क्रियते, किन्तु दोषप्रदर्शनमेव क्रियते। तैः उक्तं न्यायरत्नमालायां विस्तरेण उक्तम् इति। तस्मात् तत्र प्रक्रिया का इति तत्र ज्ञातव्यं। तत्र शास्त्रदीपिकां प्रक्रिया नोक्तम्, एवमेव अत्र उक्तमस्ति। द्वितीयं किं भवति इत्युक्ते मया उक्तं तत्र वाक्यभेदः इति द्वितीयं महान् दोषः, स एव मुख्यतया अत्र परिहरणीयः। वाक्यभेदः कथं भवति इत्युक्ते गामानय इति मया उदाहरणरूपेण अत्र विशदं करोमि। गामानय इत्यत्र गामिति पदेन आनयन गोकर्मकाणेन आनयन निरूपककर्मत्वविशिष्टा गौः इति अर्थप्रतीतिः। अत्र विशेषो भवति गौः इति। आनय इति पदं किं वक्ति, आनयनमेव वक्ति। गोकर्मक आनयनम् इति अत्र क्रियाविशेष्यकम् अत्र वाक्यम् अस्ति। विशेष्यस्य भिन्नत्वात् वाक्यभेदः स च न परिहर्तुं शक्यते इति मत्वा इति धिया अत्र प्रथमतः वाक्यभेदः इति उच्यते। अत्र आनयनकर्मीभूता गौः आनयननिरूपककर्मविशिष्टा गौः इति गाम् इति पदेन गोकर्मक आनयनम् इति आनयने इति वाक्यभेदो जातः इति। तर्हि तेन एवं वक्तुं शक्यते, यद्यपि अत्र एकैकमपि पदं भिन्नं वाक्यं जनयति, परन्तु प्रयोजनैकत्वात् सर्वं मिलित्वा एकं मुख्यं विशेष्यं स्वीकृत्य तत्र सर्वे पदार्थाः अन्वीयन्ते इति चेत् तर्हि एकं वाक्यं लभ्यते खलु इति। प्रयोजनैकत्ववशात् अत्र एकं वाक्यम् इति चेत् तर्हि स्थलान्तरे दोषः प्रदर्श्यते। इत्युक्ते यजेत स्वर्ग इति एकं वाक्यं, स्वर्गफलं पशुर्हविः अग्निर्देवता इति वाक्यचतुष्टयं मया प्रयोज्यते। अत्र एकवाक्यत्वं भवति वा? एकवाक्यत्वसम्पादनार्थम् अत्र पदं किमपि नास्ति। तेषां मध्ये पदमेव अत्र अर्थप्रत्यायककारणम्। एतादृश चतुर्षु वाक्येषु मध्ये मिलित्वा एकं वाक्यं जननीयम् इति सूचनार्थं पदं किमपि नास्ति। तस्मात् अत्र एकवाक्यत्वं स्यात् तव मते। चत्वारि वाक्यानि वर्तन्ते। यजेत स्वर्गफलं, तस्यैव यागस्य स्वर्गफलम् इति मया योजनीयं खलु, तदर्थम् अत्र किमपि नास्ति। अत्र पशुर्हविः अग्निर्देवता इति। अत्र दर्शपूर्णमासाभ्यां यजेत इत्यस्ति। उपरि अत्र वैशद्यात्तम् उपरि कोटि स्वयमेव कल्पयति। दर्शपूर्णमासाभ्यां यजेत इत्यस्ति। अत्र प्रयाजवाक्यानि सन्ति, अनुयाजवाक्यानि सन्ति। तत्रापि एकवाक्यता स्यात् इति आपत्तिः उच्यते। अयि भो तत्र इष्टमेव खलु, एकवाक्यता प्रयोजनैकत्वात् एकवाक्यता इष्टमेव खलु, इष्टं, परन्तु वाक्यात् न भवति, प्रकरणानुमेयं तत् वाक्यात् न सम्पादयितुं शक्यते। तर्हि वाक्ये विनियोगः अत्र आपतति, परन्तु सिद्धान्ते प्रकरणेनैव अत्र विनियोगः आगच्छति इति कृत्वा वाक्यात् तत्र एकप्रयोजनवशात् एकवाक्यत्वम् इति त्वया न वक्तुं शक्यते इति द्वितीयो दोषः। तृतीयस्तु अतिशोभनो राजपुरुषः इति अत्र वाक्यमस्ति। अतिशयान्वितशोभनगुणं, तत्र समासे किं भवति? अतिशयः इति पदार्थः शोभनगुणे अन्वयति। राजपुरुषः इति राज्ञः पुरुषः इति तत्र राजशब्दः पुरुषशब्दे अन्वयति। तत्र पदार्थान्तर सामान्यतया पदार्थान्तर अन्वित स्वार्थबोधनमेव अत्र प्रक्रिया स्वीकृता खलु। अत्र अतिशोभनः इति अतिशयान्वितशोभनगुणे अन्वयं प्राप्य तत्र व्यापारः समाप्तः। राजपुरुषः इत्यत्रापि अत्र परस्परम् अन्वयं प्राप्य व्यापारः समाप्तः। अतिशोभनः इति पदस्य, राजपुरुष इति पदस्य पुनः अन्वयार्थम् अत्र करणं किमपि नास्ति। यतोहि अत्र आकाङ्क्षा शान्ता वर्तते, व्यापारस्तु समाप्त एव इति कृत्वा तादृशस्थले
त्वया अत्र वाक्यार्थवर्णनं न कर्तुं शक्यते इति प्राभाकरोत्तरे यत्र दूषणं भवति। चतुर्थं भवति रूढिर्योगात् बलीयसी इति। अश्वकर्णः इति। अश्वकर्ण इति रूढ्यर्थः वृक्षविशेषे वर्तते। अश्वकर्णः इति यदा वदामि तत्र यथा अश्वकर्णशब्देन अत्र समुदायार्थ उपस्थितो भवति तदानीमेव समये समानकाले एव अश्वशब्देन वाजिनस्य उपस्थितिः कर्णशब्देन अवयवस्य उपस्थितिः तत्र उपस्थितिस्तु तत्र समाने एव परन्तु किं भवति अश्वशब्दस्तु कर्णशब्देन अत्र इतरान्वितं सत् अश्वस्य कर्णः इति इतरान्वितं सत् स्वार्थं झटिति बोधयति। अश्वकर्णे इति शब्दं पदार्थान्त अथवा पदान्तरम् अपेक्षते। अश्वकर्णं पश्य इति मया यत्किमपि वक्तव्यं तावत्पर्यन्तं तत् विलम्बितं भवति। तस्मात् रूढ्यर्थः विलम्बितप्रवृत्तिकः यौगिकार्थः शीघ्रप्रवृत्तिकः इति वैपरीत्यबलाबलम् अत्र आगच्छति इति दोषः। स्वरूपमात्र अभिधानपक्षे तु इति स्वमतम् आरभ्यते। स्वरूपम् इत्युक्ते स्वरूपमात्र अभिहितान्वयवादः। पदं तावत् स्वस्वरूपमात्रम् अभिधीयते। अनन्तरम् अत्र अन्वयः कथम् इति प्रक्रिया उपरि भवति। अश्वकर्णः इति यदा श्रूयते तदानीं स्वरूपं वृक्षजातिम् अत्र उपस्थितो भवति। अनन्तरमेव अत्र अश्वस्य कर्णः इति तद् विलम्बितप्रवृत्तिकः इति कृत्वा अत्र सर्वसम्मतन्यायः रक्षितो भवति अश्वकर्ण इति स्थले। मम मते एतादृशदोषो न भवति इत्युक्त्वा पूर्वोक्तदोषः अत्र समासस्थलेपि एवमेव। समासस्थले किं भवति अत्र उच्यते पदार्थम् उपस्थाप्य पदस्य व्यापारः अधुना समाप्तो भवति। इतः पूर्वं मध्ये किम् उक्तम् एकवाक्यतास्थले अन्विताविधानवादे इदं मध्ये उक्तमस्ति पदानि अपर्यवसितव्यापारान् एव एकवाक्यं जनयितुं समर्थानि भवन्ति। यदि पदव्यापारः पर्यवसितश्चेत् तदनन्तरम् अत्र एकवाक्यत्वसम्पादनं नैव भवितुमर्हति इति तत्र उक्तं। प्रकृते किं भवति अत्र अतिशोभनो राजपुरुषः इत्यत्र अतिशयान्वितशोभनगुणः इति तत्र जातः। अनन्तरं राजपुरुष इत्यत्र राज्ञपुरुष राजपुरुष इति जातः। पुनः तत्र पदार्थान्तरम् उपस्थाप्य अतिशयान्वितशोभनगुणः इति पृथक् पदार्थः। अतिशयित्वम् इति पदार्थात् पृथक् अतिशयित्वं शोभनगुणत्वम् इति पदार्थात् पृथक् पदार्थः अतिशयान्वितशोभनम् इति अत्र पदार्थः। एवं राजपुरुष इति पदार्थान्तरं भवति। ते पुनः आकाङ्क्षादिवशात् अत्र तेषाम् अत्र अन्वयो भवति इति कृत्वा परम्परया अत्र अन्वयं भवति इति अत्र उच्यते। स्वमते प्राभाकरमते अत्र व्यापारस्तु समाप्तः। तस्मात् अत्र अन्वये एव न भवति इति अत्र दूषणमुक्तं। मम मते तु तथा नास्ति इति अत्र प्रक्रिया अन्वये भवति इति। अत्र एकैकमपि पदं किञ्चित् विशिष्टार्थं प्रतिपादयति। तेषु मध्ये एकं पदं तावत् मुख्यविशेष्यं प्रतिपादयति। इतरे पदार्थाः तत्र लक्षणया तमेव अर्थं प्रतिपादयति। इत्युक्ते गामाणय इत्यत्र आनयति, उदाहरणं वदामि, आनय इति पदम् आनयन सामान्यं वाच्यतया उक्त्वा तद्व्यक्तिं लक्षयति, आनयन व्यक्तिं लक्षयति। गोपदमपि स्वार्थ अभिधानद्वारेण, गोपदेन किमुच्यते गोत्वजातिः, तदनन्तरम् अत्र अन्वयानुपपत्त्या व्यक्तिः लक्षणया, तदुपरि कर्मत्वं कुत्र अन्वयति अत्र आनयने अन्वयति। तावत्पर्यन्तम् अत्र लक्षणा गच्छति।
स्वार्थ अभिधानद्वारेण अत्र द्वारशब्दः प्रयुक्तः तस्मात् स्वार्थम् अभिधीय तद्वारेण यत् मुख्यं विशेष्यं तमेव लक्षयति इति कृत्वा गोशब्दस्यापि अयमेव अर्थः आनेन शब्दस्यापि अयमेव अर्थः इति कृत्वा वाक्यभेदः इति दोषः नागच्छति इति उक्तम् इति पर्यन्तं तत्र जातम् अत्र मया इदं पूर्वं वक्तव्यं स्यात् किमित्युक्ते पूर्वपक्षकथनावसरे पूर्वपक्षी एकं दोषम् अत्र आपतितवान् आकाङ्क्षा योग्यता सन्निधिवशात् अत्र पदार्थस्य वाक्यार्थकथन पदार्थस्य वाक्यार्थकरणत्वम् इति पक्षे दोषः एवम् उक्तमस्ति किमुक्तं तत्र पदार्थाः आकाङ्क्षा योग्यता सन्निधि एकवाक्यत्वं कथं सम्पाद्यते आकाङ्क्षादिसद्भावात् पदार्थाः वाक्यार्थं जनयन्ति इति न वक्तुं शक्यते पूर्वपक्षे न वक्तुं शक्यते कुतः इति चेत् अत्र देवदत्तः अस्ति तत्समीपे एका गौः अस्ति देवदत्तस्य दर्शनेन अयं देवदत्तः इति पदार्थज्ञानमस्ति गोपदार्थज्ञानमस्ति कस्येयं गौः इति आकाङ्क्षा अपि अस्ति तयोर्मध्ये सान्निध्यं वर्तते देवदत्तस्य गोस्वामित्वे योग्यता अपि अस्ति परन्तु दर्शनमात्रेण देवदत्तस्य गौः इति शाब्दबोधो भवति वा न भवति तदेव अत्र समाधानं तत्र न भवति इति वा पदार्थोपस्थितिमात्रेण पदार्थाः सन्ति आकाङ्क्षादिकं सन्ति इति कृत्वा तत्र उपकाराः सन्ति इति कृत्वा तेन शाब्दबोधो जायते इति त्वया यदुच्यते तन्न सङ्कचते इति पूर्वपक्षे उक्तं तस्य समाधानम् अधुना केन रूपेण उच्यते इत्युक्ते मया पूर्वम् उक्तं खलु इति प्रश्नं कृत्वा अन्विताभिधानवादेपि समानोऽयं दोषः इति तदेव मया उक्तम् अनन्तरं पूर्वपक्षं विस्मृत्य कदाचित् अस्माकं ब्रह्मस्य पूर्वपक्षं विस्मृत्य प्राभाकरे एव पूर्वपक्षी इति कदाचित् मतिर्भवति ग्रन्थशैली एवं वर्तते अन्विताभिधानवादेपि समानोऽयं दोषः कथं सामान्यम् इत्युक्ते अत्र पदार्थोपस्थितिः भवति चेदपि एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकम् इति कृत्वा अयं देवदत्तः इति पदज्ञानमपि भवति खलु तर्हि पदज्ञानं भवति आकाङ्क्षादिकं सन्ति किमर्थं तत्र शाब्दबोधः न भवति इति तुल्योऽयं दोषः इति दूषणम् उक्तं परन्तु स्वमते तर्हि तस्य समाधानं तेन किम् उक्तं यादृग अवस्थितैः पदैः पदार्था अभिहिता तादृश अवस्था अत्र तादृशपदार्थ अभावात् अन्वय अभावात् अन्वितपदार्थ अभावात् अत्र शाब्दबोधो न भवति इति तेन समाधानं उक्तं तुल्यमेव अस्मत्पक्षैः पदार्थत्वम् अत्र नास्ति इति कृत्वा तादृशस्थले अत्र अर्थबोधो न भवति तन्न दोषाय इति तावत्पर्यन्तम् उक्तम् एवं तस्मात् ये यानि दूषणानि उक्तानि तेषां समाधानं अत्र उक्तं मया उक्तप्रकारेण अत्र प्रथमस्य प्रसरे एव अत्र अवसरे एव अत्र नास्ति इति कृत्वा तत् त्यक्तम् अत्र वाक्यस्फोटपक्षमपि अत्र पदस्फोटन्यायेन निराकृतः इति अतिदेशः अत्र अस्मिन् अधिकरणे अत्र चर्चा नास्ति अन्ततो गत्वा निराकृतः तेनैव हेतुना वाक्यस्फोटोपि निराक्रियते इति अत्र केवलम् अतिदेशः क्रियते अस्मिन् अधिकरणे एवम् अत्र अधिकं दूषणं किमस्ति इत्युक्ते तत् वाक्ये एव सङ्गच्छते कथं निर्भागवादिनाम् इति अत्र एकः श्लोकः प्रयुक्तितन्त्रवादोः अतिदेशाधिक्रियाक्रमाः प्रयुक्तितन्त्रवादोः प्रसङ्गतन्त्रवादोः अतिदेशाधिक्रियाक्रमाः प्रयुक्तिशेषभेदाश्च कथं निर्भागवादिनाम् इति प्रश्नः पश्यन्तु अत्र अखण्डवाक्यस्फोटः इति उच्यते अखण्ड इत्युक्ते तत्र भागो नास्ति वाक्यार्थः निर्भागः इति धिया प्रश्नः वाक्यार्थनिर्भागश्चेत् तर्हि
ज्योतिष्ठोमेन स्वर्गकामो यजेत इति तस्मिन् वाक्ये यदि अखण्डं भवति तत्र भागो नास्ति चेत् तत्र किं प्रधानं किम् अङ्गं तत्र पशवक्ये अत्र पुरोडाशाः अनुयाजाः प्रयाजाः तेषां सम्बन्धः तत् कथम् एकस्मात् वाक्यात् अखण्डवाक्यात् लभ्यते इति अत्र प्रसङ्गस्य अवसरो नास्ति तन्त्रः बाधः इति वैपरीत्यक्रमेण प्रसङ्गतन्त्रबाधोः अतिदेश अधिक्रिया क्रमाः पञ्चमाध्यायः प्रयुक्तिशेषभेदाः च कथं निर्भागवादिनाम् इति अखण्डवाक्यार्थविषये एतादृश अत्र द्वितीयाध्यायम् आरभ्य सर्वं शास्त्रं यत्तं स्यात् इति कृत्वा तन्न स्वीकर्तुं शक्यते इति अत्र समाधीयते इति कृत्वा गिरिधरशर्मणां